विष्णवे नम योगिने एकदशी च निमित्ता अवश्य श्रवणक्री नमोस्तु नमोस्त नित्यं नमस्ते पीतवाससे नमस्ते रूपाय नमस्ते जल रूप नमस्ते सर्वसंस्थाय नमस्ते जलशायिने नमस्ते क्षितिरूपाय नमस्ते तेजसात्मने नमस्ते वायुरूपाय नमस्ते व्योमरूपिणे त्वं देवः सर्वभूतानां प्रभुस्त्वमसि उच्चयः त्वमुङ्कारो वषट्कारा सर्वत्रैव च संस्थिता त्वमादि सर्वदेवानां तव चारीण विद्यते त्वं भूस्त्वं च भो देव त्वं जनस्त्वं महास्मृतः त्वं तपस्त्वं च सत्यं च त्वयि देवचराचरं त्वत्तो भूतमिदं विश्वं त्वदुद्भूता त्वत्ता त्वत्तः शास्त्राणि दातानि त्वत्तो यज्ञः प्रतिष्ठितः त्वत्तो रुक्षाविरुद्धश्च त्वत्ता सर्वावनौषधी पशवपक्षिणः सर्पास्तत्त एव जनार्दन ममापि देवदेवेश राजा दुर्जयसज्ञतः आगतोऽभ्यागतस्तस्य आतिथ्यं कर्तुमुत्सहे तस्य मे निर्धनस्याद्य जगत्पते भक्तिनम्रस्य देवेश कुरुष्वान्नाद्य सञ्चयम् यं स्पृशामि हस्तेन यं पश्यामि चक्षुषां वृक्षं वा तृणकन्दं वा तत्तन्नं चतुर्विधं तथा त्वन्यतमं वापि यद्धातं मनसा मया तत्सर्वं सिद्धितं मह्यं नमस्ते परमेश्वरम् इति स्तुत्या तु देवेश स्तुतोष जगतां पतिः मुनिस्तस्य स्वतं रूपं दर्शयामासके والله <applause>